ॐ श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करं शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः परमार्थतः तु नादत्ते कस्यचित् पापं न चैव सुकृतं विभुः अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः न आदत्ते न च गृह्णाति भक्तस्य अपि कस्यचित् पापं न च एव आदत्ते सुकृतं भक्तैः प्रयुक्तं विभुः किमर्थं तर्हि भक्तैः पूजादिलक्षणं यागदानहोमादिकं च सुकृतं प्रयुज्यते इत्याह अज्ञानेन आवृतं ज्ञानं विवेकविज्ञानं तेन मुह्यन्ति करोमि कारयामि भोक्ष्ये भोजयामि इत्येवं मोहं गच्छन्ति अविवेकिनः संसारिणः जन्तवः ज्ञानेन तु तदज्ञानम् येषां नाशितमात्मनः तेषामादित्यवज्ञानं प्रकाशयति तत्परम् ज्ञानेन तु येन अज्ञानेन आवृताः मुह्यन्ति जन्तवः तत् अज्ञानम् येषां जन्तूनां विवेकज्ञानेन आत्मविषयेण नाशितम् आत्मनः भवति तेषां जन्तूनाम् आदित्यवत् यथा आदित्यः समस्तं रूपजातम् अवभासयति तद्वत् ज्ञानं ज्ञेयं वस्तु सर्वं प्रकाशयति तत्परं परमार्थतत्त्वम् यत् परं ज्ञानं प्रकाशितम् तद्बुद्धयस्तदात्मानः तन्निष्ठास्तत्परायणाः गच्छन्त्यपुनरावृत्तिं ज्ञाननिर्धूतकल्मषाः तस्मिन् ब्रह्मणि गताः गता बुद्धिः येषां ते तद्बुद्धयः तदात्मानः तद् एव परं ब्रह्म आत्मा येषां ते तदात्मानः तन्निष्ठाः निष्ठा अभिनिवेशः तात्पर्यं सर्वाणि कर्माणि सन्न्यस्य तस्मिन् ब्रह्मणि एव अवस्थानं येषां ते तन्निष्ठाः तत्परायणाश्च तदेव परम् अयनं परागतिः येषां भवति ते तत्परायणाः केवलात्मरतयः इत्यर्थः येषां ज्ञानेन नाशितम् आत्मनः अज्ञानं ते गच्छन्ति एवं विधाः अपुनरावृत्तिम् अपुनर्देहसम्बन्धं ज्ञाननिर्धूतकल्मषाः यथोक्तेन ज्ञानेन निर्धुतः नाशितः कल्मषः पापादिसंसारकारणदोषः येषां ते ज्ञाननिर्धूतकल्मषाः यतयः इत्यर्थः येषां ज्ञानेन नाशितम् आत्मनः अज्ञानं ते पंडिताः कथं तत्त्वं पश्यन्ति इत्युच्यते विद्या विनय संपन्ने ब्राह्मणे गविहस्तिनि शुनि चैव श्वपाके च
पंडिताः समदर्शिनः विद्या विनय संपन्ने विद्या च विनयश्च विद्या विनयौ विनयः उपशमः ताभ्यां विद्याविनयाभ्यां संपन्नः विद्याविनयसंपन्नः विद्वान् विनीतश्च यः ब्राह्मणः तस्मिन् ब्राह्मणे गवी हस्तिनी शुनी च एव श्वपाके च पंडिताः समदर्शिनः विद्याविनयसंपन्ने उत्तमसंस्कारवती ब्राह्मणे सात्विके मध्यमायां च राजस्यां गवी संस्कारहीनायाम् अत्यन्तम् एव केवलतामसे हस्त्यादौ च सत्त्वादिगुणैः तेजैः च संस्कारैः तथा राजसैः तथा तामसैः च संस्कारैः अत्यन्तम् एव अस्पृष्टं समम् एकम् अविक्रियं तत् ब्रह्मद्रष्टुं शीलं येषां ते पंडिताः समदर्शिनः ननु अभोज्यानाः ते दोषवन्तः समासमाभ्यां विषमसमे पूजातः इति स्मृतेः न ते दोषवन्तः कथम् इहैव तैर्जितः सर्गः येषां साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्माद् ब्रह्मणि ते स्थिताः इह एव जीवद्भिः एव तैः समदर्शिभिः पंडितैः जितः वशीकृतः सर्गः जन्म येषां साम्ये सर्वभूतेषु ब्रह्मणि समभावे स्थितं निश्चलीभूतं मनः अन्तःकरणम् निर्दोषं यद्यपि दोषवत्सु स्वपाकादिषु मूढैः तद्दोषैः दोषवत् इव विभाव्यते तथापि तद्दोषैः अस्पृष्टम् इति निर्दोषं दोषवर्जितं हि अस्मात् न अपि स्वगुणभेदभिन्नं निर्गुण निर्गुणत्वात् चैतन्यस्य वक्ष्यति च भगवान् इच्छादीनां क्षेत्रधर्मत्वम् अनादित्वात् निर्गुणत्वात् इति च न अपि अन्त्याः विशेषाः आत्मनः भेदकाः सन्ति प्रतिशरीरं तेषां सत्त्वे प्रमाणानुपपत्तेः अतः समं ब्रह्म एकं च तस्मात् ब्रह्मणि एव ते स्थिताः तस्मात् न दोषगन्धमात्र अपि तान् स्पृशति देहादि संघातात्मदर्शनाभिमानाभावात् तेषां देहादि संघातात्मदर्शनाभिमानवत् विषयं तु तत्सूत्रं समासमाभ्यां विषमसमे पूजातः इति पूजाविषयत्वेन विशेषणात् दृश्यते हि ब्रह्मवित् षडङ्गवित् चतुर्वेदवित् इति पूजादानादौ गुणविशेषसम्बन्धः कारणम् ब्रह्म तु सर्वगुणदोषसम्बन्धवर्जितम् इति अतः ब्रह्मणि ते स्थिताः इति युक्तम् कर्मविषयं च समासमाभ्याम् इत्यादि इदं तु सर्वकर्मसन्न्यासविषयं प्रस्तुतम् सर्वकर्माणि मनसा इत्यारभ्य अध्यायपरिसमाप्तेः यस्मात् निर्दोषं समं ब्रह्म आत्मा तस्मात् न प्रहृष्येत् प्रियं प्राप्य नो द्विजेत् प्राप्य चाप्रियं स्थिरबुद्धिरसम्मूढः ब्रह्मविद् ब्रह्मणि स्थितः न प्रहृष्येत्
प्रहर्षं न कुर्यात् प्रियम् इष्टं प्राप्य लब्ध्वा न उद्विजेत् प्राप्य च अप्रियम् अनिष्टं लब्ध्वा देह मात्रात्मदर्शिनां हि प्रियाप्रिय प्राप्ति हर्ष विषादौ कुर्वाते न केवलात्मदर्शिनः तस्य प्रियाप्रियप्राप्त्यसम्भवात् किञ्च सर्वभूतेषु एकः समः निर्दोषः आत्मा इति स्थिरा निर्विचिकित्सा बुद्धिः यस्य सः स्थिरबुद्धिः असम्मूढः सम्मोहवर्जितश्च स्यात् यथोक्त ब्रह्मवित् ब्रह्मणि स्थितः अकर्मकृत् सर्वकर्मसन्न्यासी इत्यर्थः किंच ब्रह्मणि स्थितः बाह्यस्पर्शेष्वसक्तात्मा विन्दत्यात्मनि यत्सुखं स ब्रह्मयोगयुक्तात्मा सुखमक्षयमश्नुते बाह्यस्पर्शेषु बाह्याश्च ते स्पर्शाश्च बाह्यस्पर्शाः स्पृश्यन्ते इति स्पर्शाः शब्दादयः विषयाः तेषु बाह्यस्पर्शेषु असक्तः आत्मा अन्तःकरणं यस्य सः अयम् असक्तात्मा विषयेषु प्रीतिवर्जितः सन् विन्दति लभते आत्मनि यत् सुखं तत् विन्दति इत्येतत् सः ब्रह्मयोगयुक्तात्मा ब्रह्मणि योगः समाधिः ब्रह्मयोगः तेन ब्रह्मयोगेन युक्तः समाहितः तस्मिन् व्यापृतः आत्मा अन्तःकरणं यस्य सः ब्रह्मयोगयुक्तात्मा सुखम् अक्षयम् अश्नुते व्याप्नोति तस्मात् बाह्यविषयप्रीतेः क्षणिकायाः इन्द्रियाणि निवर्तयेत् आत्मनि अक्षयसुखार्थी इत्यर्थः इतश्चेत् निवर्तयेत् ये हि संस्पर्शजा भोगाः दुःखयोनय एव ते आद्यन्तवन्तः कौन्तेय न तेषु रमते बुधः ये हि यस्मात् संस्पर्शजाः विषयेन्द्रियसंस्पर्शेभ्यः जाताः भोगाः भुक्तयः दुःखयोनयः एव ते अविद्याकृतत्वात् दृश्यन्ते हि आध्यात्मिकादीनि दुःखानि तन्निमित्तानि एव यथा इहलोके तथा परलोके अपि इति गम्यते एव शब्दात् न संसारे सुखस्य गन्धमात्रमपि अस्ति इति बुद्धा विषयमृगतृष्णिकायाः इन्द्रियाणि निवर्तयेत् न केवलं दुःखयोनय एव आद्यन्तवन्तश्च आदिः विषयेन्द्रियसंयोगः भोगानाम् अन्तश्च तद्वियोगः एव अतः आद्यन्तवन्तः वन्तः अनित्याः मध्यक्षणभावित्वात् इत्यर्थः कौन्तेय न तेषु भोगेषु रमते बुधः विवेकी अवगतपरमार्थतत्त्वः अत्यन्तमूढानाम् एव हि विषयेषु रतिः दृश्यते यथा पशुप्रभृतीनाम् अयं च श्रेयमार्गप्रतिपक्षी कष्टतमः दोषः सर्वानर्थप्राप्तिहेतुः दुर्निवारश्च इति तत्परिहारे यत्नाधिक्यं कर्तव्यम् इति आह भगवान् शक्नोतीहैव यः सोढुं प्राक्शरीरविमोक्षणात् कामक्रोधोद्भवं वेगं स युक्तः स सुखी नरः शक्नोति उत्सहते इहैव
जीवन एव यः सोढुं प्रसहितुं प्राक् पूर्वं शरीरविमोक्षणात् आमरणात् इत्यर्थः। मरणसीमाकरणं जीवतोऽवश्यं भावि हि कामक्रोधोद्भवः वेगः अनन्तनिमित्तवान् हि सः इति। यावत् मरणं तावत् न विसृम्भणीयः इत्यर्थः। कामः इन्द्रियगोचरप्राप्ते इष्टे विषये श्रूयमाने स्मर्यमाने वा अनुभूते सुखहेतौ या गर्धिः तृष्णा सः कामः। क्रोधश्च आत्मनः प्रतिकूलेषु दुःखहेतुषु दृश्यमानेषु श्रूयमानेषु स्मर्यमाणेषु वा यः द्वेषः सः क्रोधः। तौ कामक्रोधौ उद्भवः यस्य यस्य वेगस्य सः कामक्रोधोद्भवः वेगः रोमाञ्चन प्रहृष्टनेत्रवदनादिलिङ्गः अन्तःकरणप्रक्षोभरूपः कामोद्भवः वेगः गात्र गात्र प्रकम्प प्रस्वेद सन्दष्टोष्टपुटरक्तनेत्रादिलिङ्गः क्रोधोद्भवः वेगः। तं कामक्रोधोद्भवं वेगं यः उत्सहते प्रसहते सोढुं प्रसहितुं सः युक्तः योगी सुखी च इह लोके नरः। कथं भूतश्च ब्रह्मणि स्थितः ब्रह्म प्राप्नोति इति आह भगवान्। योऽन्तः सुखोपरारामः अन्तर्ज्योतिरेव यः स योगी ब्रह्मनिर्वाणं ब्रह्मभूतोऽधिगच्छति। यः अन्तः सुखः अन्तः आत्मनि सुखं यस्य सः अन्तः सुखः तथा अन्तरेव आत्मनि आरामः आरमणं क्रीडा यस्य सः अन्तरारामः तथा एव अन्तः एव आत्मनि एव ज्योतिः प्रकाशः यस्य सः अन्तर्ज्योतिः एव। यः ईदृशः सः योगी ब्रह्मनिर्वाणं ब्रह्मणि निवृत्तिं मोक्षम् इह जीवन एव ब्रह्मभूतः सन् अधिगच्छति प्राप्नोति। किञ्च लभन्ते ब्रह्मनिर्वाणं ऋषयः क्षीणकल्मषाः छिन्नद्वैधायतात्मानः सर्वभूतहिते रताः। लभन्ते ब्रह्मनिर्वाणं मोक्षं ऋषयः सम्यक् दर्शिनः सन्न्यासिनः क्षीणकल्मषाः क्षीणपापाः निर्दोषाः छिन्नद्वैधाः छिन्नसंशयाः यतात्मानः संयतेन्द्रियाः सर्वभूतहिते रताः सर्वेषां भूतानां हिते आनुकूल्ये रताः अहिंसकाः इत्यर्थः। किञ्च कामक्रोधवियुक्तानां यतीनां यतचेतसाम् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनाम्। कामक्रोधवियुक्तानां कामश्च क्रोधश्च कामक्रोधौ ताभ्यां वियुक्तानां यतीनां सन्न्यासिनां यतचेतसां संयतान्तःकरणानाम् अभितः उभयतः जीवितां जीवतां मृतानां च ब्रह्मनिर्वाणं मोक्षः वर्तते
विदितात्मनां विदितः ज्ञातः आत्मा येषां ते विदितात्मनः तेषां विदितात्मनां सम्यग्दर्शिनाम् इत्यर्थः। सम्यग्दर्शननिष्ठानां सन्न्यासिनां सद्यः मुक्तिः उक्ता। कर्मयोगश्च ईश्वरार्पितसर्वभावेन ईश्वरी ब्रह्मणि आधाय क्रियमाणः सत्वशुद्धि सत्वशुद्धि सर्वकर्म संन्यास क्रमेण मोक्षाय इति भगवान् पदे पदे अब्रवीत् वक्ष्यति च। अथ इदानीं ध्यानयोगं सम्यक् दर्शनस्य अन्तरङ्गं विस्तरेण वक्ष्यामि इति तस्य सूत्रस्थानीयान् श्लोकान् उपदिशति स्म। स्पर्शान् कृत्वा बहिर्बाह्यान् चक्षुश्चैवान्तरे भ्रुवोः प्राणापानौ समौ कृत्वा नासाभ्यन्तरचारिणौ यतेन्द्रियमनोबुद्धिः मुनिर्मोक्षपरायणः विगतेच्छाभयक्रोधः यः सदा मुक्त एव सः। स्पर्शान् शब्दादीन् कृत्वा बहिः बाह्यान् श्रोत्रादिद्वारेण अन्तः बुद्धौ प्रवेशिताः शब्दादयः विषयाः तान् अचिन्तयतः शब्दादयः बाह्याः बहिः एव कृताः भवन्ति तान् एवं बहिः कृत्वा चक्षुः च एव अन्तरे भ्रुवोः कृत्वा इति अनुषज्यते। तथा प्राणापानौ नासाभ्यन्तरचारिणौ समौ कृत्वा यतेन्द्रियमनोबुद्धिः यतानि संयतानि इन्द्रियाणि मनः बुद्धिः यस्य सः यतेन्द्रियमनोबुद्धिः मननात् मुनिः सन्न्यासी मोक्षपरायणः एवं देहसंस्थानात् मोक्षपरायणः मोक्षः एवं परम अयनं परागतिः यस्य सः अयं मोक्षपरायणः मुनिः भवेत्। विगतेच्छा भयक्रोधः इच्छा च भयं च क्रोधश्च इच्छा भयक्रोधाः ते विगताः यस्मात् सः विगतेच्छा भयक्रोधः यः एवं वर्तते सदा सन्न्यासी मुक्तः एव सः न तस्य मोक्षायान्यः कर्तव्यः अस्ति। एवं समाहितचित्तेन किं विज्ञेयम् इति उच्यते। भोक्तारं यज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति। भोक्तारं यज्ञतपसां यज्ञानां तपसां च कर्तृरूपेण देवतारूपेण च सर्वलोकमहेश्वरं सर्वेषां लोकानां महान्तम् ईश्वरं सुहृदं सर्वभूतानां सर्वप्राणिनां प्रत्युपकारनिरपेक्षतया उपकारिणं सर्वभूतानां हृदयेशयं सर्वकर्मफलाध्यक्षं सर्वप्रत्ययसाक्षिणं मां नारायणं ज्ञात्वा शान्तिं सर्वसंसारोपरतिं ऋच्छति प्राप्नोति। ओम तत्सत। इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मसन्न्यासयोगो नाम पञ्चमोऽध्यायः इति श्रीमद् परमहंस परिव्राजक आचार्य पूज्यपाद श्री शंकर भगवता कृतौ श्रीमद्भगवद्गीता भाष्ये प्रकृतिगर्भः नाम पंचमः अध्यायः। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय
पूर्णमेवावशिष्यते। ओम शांति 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 ही।